गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्मत् श्रीगुरुचरणारविन्दाभ्यां नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रे शमूर्जं दुहाना धेनुर्वागस्मानुपदुष्टुतयतु अयं मुहूर्तः शुभमुहूर्तो अस्तु आचम्या ओं केशवाय स्वाहा। अपवित्रः पवित्रो वा सर्वावस्थ अङ्गतोऽपि वा यस्परेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। त्र्याचामेतद्विः सकृदुपस्पृश्य यत्सव्यं पाणिं पादौ प्रोक्षिरसिक्षुषेनासिके श्रोत्रे उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्मतमारभेत्। प्राणायामेव नियोगः ओं भूः ओं भुवः ओगुं स्वः वो महः वो जनः वो तपः ओगुं सत्यं तत्स पितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् वोमापो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरोम्। यजमानस्युपादृतक्षेद्वारा परमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं शुभाभ्यां तुभे शोभने अभ्युदय मंगलमुहूर्ते महाविष्णोहराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलयुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मिरोह दक्षिणदिग्भागे गोदावरीतटी समीपे समस्तदेवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमायण स्वस्ति श्रीक्रोधिनाम संवत्सरे दक्षिणाजने वर्षऋतो श्रावणमासे कृष्णपक्षे चतुर्दश्यां वातरः वातरोस्तु शुभवासरे भानुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषणविशिष्टायां शुभतिथौ परमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं श्रीमान् श्रीमतः गोत्रोद्भवस्य पराशुगोत्रोद्भवस्य प्रियंका से नामधेयस्य मीना सरकार नामधेयस्य तह कुटुंबानां सुजयपाल नामधेयस्य आरतीपाल नामधेयस्य इंद्राणीपाल नामधेयस्य सह कुटुंबानां ओलेमान गोत्रोद्भवस्य ब्रह्मानंददास नामधेयस्य वृषभराशो जातस्य मनोज कुमार कोटनी नामधेयस्य श्रीकुलगोत्रोद्भवस्य मनोज कुमार कोटनी नामधेयस्य मीनराशौ उत्तराभाद्रा नक्षत्रे जातस्य कल्पना नाम्नीं ज्येष्ठा नक्षत्रे वृश्चिकराशौ जातस्य कोटनी दर्शनी नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य कोटनी धरणी नामधेयस्य सह कुटुंबानां रामझिडाक्षरी गोत्रोद्भवस्य हरिलाल भारती भाई नामधेयस्य पुनर्वसु नक्षत्रे मिथुनराशौ जातस्य सुजाता भाई नामधेयस्य कांटे कर्तहत्र नामधेयस्य हस्ता नक्षत्रे कन्याराशौ जातस्य श्रवण महर्षि गोत्रोद्भवस्य देवुल्लपल्ली स्वाति नामधेयस्य विशाखा नक्षत्रे तुलाराशौ जातायाः देवुल्लपल्ली ज्योति नामधेयस्य देवुल्लपल्ली रामू नामधेयस्य उत्तरफल्गुनी नक्षत्रे कन्याराशौ जातस्य विवेक नामधेयस्य शशिकांत नामधेयस्य विश्वास नामधेयस्य सह कुटुंबानां हेविड़ा मांटी नामधेयस्य डिंपल नामधेयस्य जानकी जाग नामधेयस्य शीला जॉर्ज नामधेयस्य कश्यप गोत्रोद्भवस्य नेत्रा देशपांडे नामधेयस्य मोदगिल गोत्रोद्भवस्य नंदिनी मिश्रा नामधेयस्य उत्तराभाद्रा नक्षत्रे मीनराशौ जातस्य अव्यन अद्वित मिश्रा नामधेयस्य मघा नक्षत्रे सिंहराशौ जातस्य नवनीत मिश्रा नामधेयस्य सत्यनारायण दुबे नामधेयस्य जयंती दुबे नामधेयस्य विश्वामित्र गोत्रोद्भवस्य यश संतोष नामधेयस्य पूर्वफल्गुनी नक्षत्रे सिंहराशौ जातस्य विष्णु गोत्रोद्भवस्य शोभिता नामधेयस्य श्रवणा नक्षत्रे मकर राशौ जातस्य कौशिक गोत्रोद्भवस्य ऋषस्तेजजु नामधेयस्य वृश्चिक राशौ जातस्य देव भरद्वाज गोत्रोद्भवस्य अनुकौल नामधेयस्य कृत्तिका नक्षत्रे वृषभ राशौ जातस्य आशीष भट्ट नामधेयस्य शतभिषक नक्षत्रे कुंभ राशौ जातस्य विश्वामित्र गोत्रोद्भवस्य संतोष नामधेयस्य पूर्वफल्गुनी नक्षत्रे सिंहराशौ जातस्य भार्गवस गोत्रोद्भवस्य नरेन भार्गव नामधेयस्य कन्या राशौ चित्ता नक्षत्रे जातस्य शिवगोत्रोद्भवस्य सचिन हिरेमत नामधेयस्य मृगशीर्षा नक्षत्रे वृषभराशौ जातस्य कश्यप नामधेयस्य कर्काटकराशौ जातस्य पशुपुल कश्यप गोत्रोद्भवस्य हर्ष बिपिन सखा वाला नामधेयस्य कर्काटराशौ जातस्य पशुरेड्डी गोत्रोद्भवस्य तोटपुल्ल राव नामधेयस्य रमा देवी नामधेयस्य रविबाबू नामधेयस्य परिचर्ल गोत्रोद्भवस्य कोंडूर प्रसाद नामधेयस्य पूर्वाषाढ़ा नक्षत्रे धनुर्राशौ जातस्य कश्यप गोत्रोद्भवस्य अंसर गुलाब सिंह पल्लवी नामधेयस्य सहकुटुंबानां रघुकुल गोत्रोद्भवस्य वेणोद गणपति नामधेयस्य पूर्वा भाद्रा नक्षत्रे सिंहरासो जातस्य
कागितालगोत्रोद्भवस्य प्रसादनामधेयस्य कनकदुर्गानाम्नी विष्णुगोत्रोद्भवस्य मुनिरत्नम्मनामधेयस्य कृष्णमूर्तिनामधेयस्य वेङ्कटशिवप्रसादनामधेयस्य शाण्डिल्यगोत्रोद्भवस्य शुभं परुच्चे नामधेयस्य श्रद्धा परेक नामधेयस्य कश्यपगोत्रोद्भवस्य वीणानाम्नीं सचिन्नामधेयस्य राकुलेरगोत्रोद्भवस्य सुजय प्रताप सिंह नामधेयस्य कुंभराशो जातस्य भरद्वाजगोत्रोद्भवस्य राजगोपाल नामधेयस्य मीनराशो पूर्वभाद्रा नक्षत्रे जातस्य चिट्टिल्लागोत्रोद्भवस्य चंद्रशेखर तुंगल नामधेयस्य सिंहराशो जातस्य अखिला तुंगाल नामधेयस्य मेषराशो अश्विनी नक्षत्रे जातस्य पैडिपालगोत्रोद्भवस्य कृष्णकिशोर नामधेयस्य श्रवण नक्षत्रे मकरराशो जातस्य वेंकट गायत्री नाम्नीं हस्त नक्षत्रे कन्याराशो जातायाः नागयशश्री लक्ष्मीनामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशो जातस्य लौक्य श्रीनामधेयस्य भरणनक्षत्रे मेषराशो जातस्य पृथिवी कश्यपगोत्रोद्भवस्य राजु निडदवलु नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशो जातस्य माणिक्याल राजु नामधेयस्य धनिष्ठा नक्षत्रे कुंभराशो जातस्य अच्छमांबा नामधेयस्य भरतवर्मा नामधेयस्य पूर्वाषाढ़ नक्षत्रे धनुराशो जातस्य स्नेहा भरत नामधेयस्य कुंभराशो जातस्य नलिनी आर नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशो जातस्य शिवगोत्रोद्भवस्य रामो नामधेयस्य वेंडा नामधेयस्य संतोष नामधेयस्य सह कुटुंबानां शिवगोत्रोद्भवस्य अंबिका नामधेयस्य सह कुटुंबानां गौतमसगोत्रोद्भवस्य सुब्रह्मण्यशास्त्री नामधेयस्य सौभाग्यलक्ष्मी नामवत्याः सह कुटुंबानां श्रीमान् गोत्रः शिवगोत्रोद्भवस्य तनुश्री चाकुंडे नामधेयस्य मधुकर चाकुंडे नामधेयस्य नंदा चौकुंडे नामधेयस्य तुलाराशौ जातस्य वृश्चिकराशो जातस्य आयुषाभिवृद्ध्यर्थं जमानस्य सह कुटुंबानां सबान्धवानां क्षेमस्थैर्यधैर्यवीर्य विजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं इष्टकाम्याभिवृद्ध्यर्थं पुत्रपौत्राभिवृद्ध्यर्थं राजद्वारे राजमुखे सर्वदा दिग्विजयता फलसिद्ध्यर्थं यजमानस्य शीघ्रातिशीघ्रमेव राहुकेतु संपुटित कालदोष निर्हरणद्वारा समस्त आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं सकल कार्येषु दिग्विजयता सिद्ध्यर्थं सत्संतान सकल सौभाग्य पुण्यफलावाप्त्यर्थं नागप्रतिमाशोधन पूर्वक अभिषेचनाख्यं कर्म करिष्ये। ओम नमो सर्पेभ्यो एके च पृथिवी मनु ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वासूर्यस्य रश्मिषु येषामप्तुषतः कृतं तेभ्यः सर्पेभ्यो नमः या इषवो या दुधाना नाम ये वा वनस्पति गुम्रनो एवा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः निघृष्येर्वसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रदुकु अग्निर्विभ्राष्टिवदनः वायुष्वेसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव तङ्गभिषेचने विनियोगः ध्यायामि ध्यानं समर्पयामि आवाहयामि सुब्रह्मण्योगुं सुब्रह्मण्योम ध्यायामि ध्यानं समर्पयामि आवाहयामि ओम असुनीते पुनरस्मात् चक्षुः पुनः प्राणमिहनो देहि भोगं जोक्पश्येमसूर्यमुच्चरन् तमनुमते मृळय आनस्वस्ति अमृतं वै प्राणामृतमापः प्राणानेव यथा स्थानम् उपह्वयते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन प्रतिमेऽस्मिन् सन्निधिं कुरु अस्मिन् प्रतिमायां श्रीवल्लीदेवसेना समेत सुब्रह्मण्येश्वर स्वामी देवताम् आवाहयामि स्थापयामि पूजयामि तदङ्गाभिषेचने विनियोगः ओम आप्याजस्व समेतुते विश्वतः सोमवृष्णियं भवावाजस्य संगधे अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषज अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमायसलिलानि तक्षप्त्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्र अक्षरा परमे व्योमन् ओम आप्याजस्व समेतुते विश्वतः सोमवृष्णियं भवावाजस्य संगधे ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रवन्यवभूतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्याम् उत ते नमः यात इषु शिवतवा शिवं बभूवते धनुः शिवा च रव्या जातवतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशं तमया गिरिशं ताभिचाकसीः यामिषं गिरिशं तहस्ते बिभर्ष्यस्तवे
शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुषं जगतु शिवेन वचसा त्वा गिरिशाच्चापदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतु अध्यवोचिदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वाञ्जम्भयन् सर्व आचयादु धान्यः असो यस्ताम्रो अरुणबुत बभ्रुस्सु मङ्गलः ये चेमागुं रुद्राभितो दिक्षु स्थिताः सहस्रसो वैशागुं हेड ईमहे असव्योपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वा नोऽहं तेभ्यो कर्णमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्यां याश्च ते हस्तैषवः पराता भगवो वप अवदत्य धनुस्त्वगुं सहस्राख्यशते शुधे निशीर्यशल्यानां मुखा शिवो नः सुमना भव विद्यन् धनुः कपर्दिनोऽभिशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विष्पदस्तव यक्ष्मजा परिभुजां नमस्ते अस्त्वायुधायाना ददाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्ति विश्वतः अधो यजुधिस्तवारे अस्मन्निधेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्लेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषा अनुयन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराजत्विषीमते पथीनां पतये नमो नमो बभ्रुषाज विव्याधिरेणानां पतये नमो नमो हरिकेशाजोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ताविने क्षेत्राणां पतये नमो नमः सूतायाहंत्याजवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाजकक्षाणां पतये नमो नमो भवन्तये वारिवत्कृतायोषधीनां पतये नमो नमो निचेरवे परिचराजारण्यानां पतये नमो नमस्तृकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमो सिमध्यो न कञ्चरद्भ्यो प्रकृन्तानां पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमध्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसुदद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगनाभ्यस्त्रुकुंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः शुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीधिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय शिविष्टाय च नमो मीढुष्टमादचे च मते च नमो ह्रस्वाय च वाभनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च अजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्मन्याय च नमः श्रोतस्याय च
द्वीप्याय च नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च बुद्धियाय च नमः सौभ्याय च परिसर्याय च नमो याम्याय च क्षेम्याय च नमः बुर्वर्याय च खल्याय च नमः श्लोक्याय च अपसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आदिशयनाय च आतुरधाय च नमः शूराय च अवभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्विने च कवचने च नमः श्रुताय च सुतधेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुद्धिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय धन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्ट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च दप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च कुब्बरकाय हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्प्याय च फेन्याय च नमः श्रीकप्त्याय च प्रवाह्याय च नमः इरिण्याय च प्रपत्याय च नमः किगुंशिलाय च खेनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्प्याय च नमः पागुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः भूर्म्याय च शूर्म्याय च नमः पर्ण्याय च वर्णशद्याय च नमोपगुरमाणाय च अभिघ्नते च नमः आखिदते च प्रेक्षिदते च नमो वह्किरिकेभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धतत्पते दरिद्रन्निलोहितां येषां पुरुषाणां येषां पशूनां मा भेर्मा रोमो येषां किञ्चनाममतु या ते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृजीवते इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मे सुधिक्षेद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायजे पिदादस्या मतवरुद्रप्रणीतौ मानो महान्तमुतमानोऽर्भकं मानवुक्षं तमुतमानवुक्षितं मानो वधेः पितरं मोत मातरं प्रियामानस्तनुवोर्द्ररीर्जः मानस्तोकेतन येमान आयुषिमानो गोषुमानो अश्वेशरीर्जः वीरान्मानो रुद्रभामितो अवधिर्हविष्मं तो नमसा विधेमते आरात्ते गोघ्न उतपूर्षघ्ने क्षेद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिजदेव ब्रूह्यथा च नश्चर्मजच्छः विवर्ह आहास्तु हि त्रुदङ्गर्तसंयुवानं मृगन्न भीमुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेना आह परिणोर्द्रस्य हेतर्वणक्तु परित्वेजस्य दुर्मतिरघायोः अवस्थिरा मघवध्यस्तनुष्वमीढ्वस्तोकायतनयाय मृडय मीढुष्टमशिवतम शिवोन सुवना भव परमे वृक्षायुधन्निधाय कृत्तिम्बतान आजरपिनाकं बिभ्रदागहि विकिरिरविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणसहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः प्राचीनामुखाकृतिः सहस्राणसहस्रशो ये रुद्रादिभूम्यां तेषागुं सहस्रयोजनेव धन्वान् तन्मसि अस्मिन् महत्यर्नवे एन्तरिक्षे भवा अधि नीलग्रीवाशुदिगण्ठ आशर्वादः क्षमाचराः नीलग्रीवाशुदिगण्ठादिवगुं रुद्रा उपश्रिताः हे वृक्षे तत्पिञ्जरा नीलग्रीवा विलोहिताः हे भूतानामधिपतयो विशिकासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् हे पथां पथिरक्षय ऐलमृदायव्युतः हे तीर्थानि प्रचरन् सृकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुं तश्च दिशो रुद्राविदस्थिरे तेषागुं धात्रयो जने वधन्वान् तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि एषामन्नं वातो वरुषमिष वस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेजन् विष्णो यश्च नो द्वेषितं वो जम्भे दधामि त्र्यम्बकं दजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृता आतु एते सहस्रमयितुं पाशा मृत्योर्मर्त्याय हन्तवे तान् पैन तान् यज्ञस्य मादजा सर्वान् नवजजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरतिरुद्रोमा विशान्तकः तेनान्येन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोम्
तदंगा श्री वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवताभ्यो नमः। ओम स्कंदाय नमः, ओम गुहाय नमः, ओम षण्मुखाय नमः, ओम फालनेत्रसुताय नमः, प्रभवे नमः, पिंगलाय नमः, कृत्तिकासूनवे नमः, शखिवाहनाय नमः, द्विषड्भुजाय नमः, द्विषन्नेत्राय नमः, शक्तिधराय नमः, विशिताश प्रभंजनाय नमः, तारकासुर संहारिणे नमः, रक्षोबल विमर्दनाय नमः, मत्ताय नमः, प्रमत्ताय नमः, उन्मत्ताय नमः, तुरसैन्य सुरक्षकाय नमः, देवसेनापतये नमः, प्राज्ञाय नमः, कृपालवे नमः, भक्तवत्सलाय नमः, उमासुताय नमः, शक्तिधराय नमः, कुमाराय नमः, क्रौञ्चधराय नमः, सेनान्यै नमः, ओम अग्निजन्मने नमः, विशाखाय नमः, शंकरात्मजाय नमः, शिवस्वामिने नमः, गुणस्वामिने नमः, सर्वस्वामिने नमः, सनातनाय नमः, अनन्तशक्तये नमः, क्षोभ्याय नमः, पार्वतीप्रियनन्दनाय नमः, गंगासुताय नमः, ओम शिरोद्भूताय नमः, ओम आहुताय नमः, पावकात्मजाय नमः, जृम्भाय नमः, पितृम्भाय नमः, उजृम्भाय नमः, कमलासन संस्तुताय नमः, एकवर्णाय नमः, द्विवर्णाय नमः, त्रिवर्णाय नमः, सुमनोहराय नमः, चतुर्वर्णाय नमः, पंचवर्णाय नमः, प्रजापतये नमः, अर्पतये नमः, अग्निर्गर्भाय नमः, चमे गर्भाय नमः, विश्वरेतसे नमः, सुरारिघ्ने नमः, हरिद्वर्णाय नमः, शुभकराय नमः, ओम वटुवेशभृते नमः, पूष्णे नमः, गभस्तये नमः, गुहवाहनाय नमः, गहनाय नमः, चंद्रवर्णाय नमः, कलाधराय नमः, मायाधराय नमः, महामायिने नमः, कैवल्याय नमः, शंकरात्मजाय नमः, विश्वयोनये नमः, मेयात्मने नमः, तेजोनिधये नमः, अनामयाय नमः, परमेष्ठिने नमः, परब्रह्मणे नमः, वेदगर्भाय नमः, विराट्सुताय नमः, पुलिंदकन्या भर्त्रे नमः, महासारस्वतावृताय नमः, श्रिताखिलदात्रे नमः, चोरघ्नाय नमः, रोगनाशकाय नमः, अनन्तमूर्तये नमः, आनन्दाय नमः, शिखण्डीकृतकेतनाय नमः, डम्भाय नमः, परमडम्भाय नमः, महाडम्भाय नमः, वृषाकपये नमः, कारणोत्पातदेहाय नमः, ओम कारणातीतविग्रहाय नमः, अनीश्वराय नमः, अमृताय नमः, प्राणाय नमः, प्राणायामपरायणाय नमः, विरुद्धहन्त्रे नमः, वीरघ्नये नमः, ओम रक्तास्याय नमः, श्यामकन्धराय नमः, सुब्रह्मण्याय नमः, गुहाय नमः, प्रीताय नमः, ब्रह्मण्याय नमः, ब्राह्मणप्रियाय नमः, वंशवृद्धिकराय नमः, वेदवेद्याय नमः, अक्षयफलप्रदाय नमः, नानाविध परिमलपत्रपुष्पाक्षतानि समर्पयामि, धूपं भावयामि। वद्दुले पत्यद्भवैर्दिव्यैर्नानागन्धे संयुतः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां तत्पराजाय नमः। धूपमाघ्रापयामि, साक्षात् दीपं दर्शयामि, धूपदीपानन्तरं शुद्धम् आचमनीयं समर्पयामि। नैवेद्यं भूर्भुवस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यन्त्वर्तेन परिषिञ्चाम्यमृतमस्तु अमृतोपस्तरणमसि नागराजाय नमः। समस्तर्पदेवताभ्यो नमः। समस्तनारिकेलोपहारान् निवेदयामि। प्राणापानव्यानो दानस्समानः ताम्बूलनार्ध्यक्षितान् समर्पयामि। अध नीराजनम् ओम अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते स्त्रुतरूपेभ्यः। तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्। तदंगा श्री नागराजाय नमः। कर्पूरानन्दमङ्गलदीपनीराजनन्दर्शयामि। निराजनानन्तरं शुद्धम् आचमनीयं समर्पयामि। नमस्करोमि सुब्रह्मण्येश्वर स्वामी भगवान की जय। ओम निघृष्येर्वथमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि धात्रदुः अग्निर्विभ्राष्टिवदनः वायुश्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव। सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यों मंत्रपुष्पाञ्जलितहित भावय आत्मदक्षि नमस्काराञ्जलिं समर्पयामि। चित्रमाच्छादयामि चामराभ्यां विजयामि नृत्यं दर्शयामि। गीतं श्रावयामि वाद्यं घोषयामि। आन्दोलिकानारोहयामि अश्वानारोहयामि। समस्तराजोपचार देवोपचार भक्तिपचार शक्तिपचार मंत्रोपचार तंत्रोपचार पूजां समर्पयामि। अनया ध्यान वाहन षोडशोपचार पूजनेन भगवान् सर्वात्मकः सर्वं श्री परमेश्वर सुप्रसन्नावरदा भवति। तत्फलं सुब्रह्मण्येश्वरार्पणमस्तु। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। रोचनो रोचमानश्चोभनश्चोभमानः कल्याणः स्वस्ति। ओम श्री गुरुभ्यो नमः। हरि ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीपति धीनामवित्रियवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अस्मत् श्री गुरुचरणारविन्दाभ्यां नमः। श्री गुरुभ्यो नमः। हरि ओम आचम्या ओम केशवाय स्वाहा नारायणाय स्वाहा
माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्मतमारभेत् प्राणायामेव नियोगः ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्र पितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवः सुवरोम् यजमानस्य पादुर्दक्षे द्वारा परमेश्वरमुद्दिश्य परमेश्वरप्रीत्यर्थं शुभाभ्यां दुभे शोभनेऽभ्युदय मङ्गलमुहूर्ते महाविष्णोः प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मिरोह दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णा गोदावर्योर्मध्यप्रदेशे गोदावरी नदीतटीरे श्री मुक्तेश्वर स्वामी देवता सन्निधौ समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमाणेन स्वस्ति श्री क्रोधि नाम संवत्सरे दक्षिणाजने वर्ष ऋतौ श्रावण मासे कृष्ण पक्षे चतुर्दश्यां भाद्रः भानुवात्रे भवात्रे आश्लेषा नक्षत्रे भयोगे शुभकरण एवं गुण विशेषण विशिष्टायां शुभ तिथौ परमेश्वर मध्यस्य परमेश्वर प्रीत्यर्थं श्रीमान् श्रीमतः गोत्रोद्भवस्य नानाविध गोत्रोद्भवस्य नानानामधेस्याय अखिलांड कोटि ब्रह्मांड नायकस्याय श्री सर्वस्यावृज्यतं नाम कश्यप गोत्रोद्भवस्यायाम् आसिता चटर्जी नामधेस्याय अश्विनी नक्षत्रयुक्तायां मेषराशिवशात् रूपा चटर्जी नामधेस्याय धनिष्ठा नक्षत्रयुक्तायां मकर राशिवशात् माली नाम गोत्रोद्भवस्यायां वैष्णवी सल्वादि नामधेस्याय सा कुटुम्बस्यायां भारद्वाज गोत्रोद्भवस्यायां वनमाल प्रसाद नामधेस्याय रोहिणी नक्षत्रयुक्तायां वृषभराशिवशात् धृति भरद्वाज नामधेस्याय पूर्वाभाद्र नक्षत्रयुक्तायां कुंभराशिवशात् सत्पर गोत्रोद्भवस्यायां वंदन वीरनामधेस्याय रोहिणी नक्षत्रयुक्तायां वृषभराशिवशात् लास्या नीलाजी नामधेस्याय मेषराशिवशात् चित्तसात्विका नामधेस्याय आश्लेषा नक्षत्रयुक्तायां कर्काटक राशिवशात् चित्ता सत्याराव नामधेस्याय भरणी नक्षत्रयुक्तायां कुंभराशिवशात् तस्सा कुटुम्बस्यायां पैलपाल गोत्रोद्भवस्यायां चित्ता रामलक्ष्मी नामधेस्याय पुनर्वसु नक्षत्रयुक्तायां मिथुन राशिवशात् चित्ता हिमावती नामधेस्याय पुनर्वसु नक्षत्रयुक्तायां मिथुन राशिवशात् चित्ता अद्विश्चरण नामधेस्याय पुष्यमी नक्षत्रयुक्तायां सिंहराशिवशात् चित्तमसूदनराव नामधेस्याय मखा नक्षत्रयुक्तायां सिंहराशिवशात् तस्सा कुटुम्बस्यायां स्वभ्रातृकानां डिम्पल वालेंटिना जातगोत्रोद्भवस्याय फेमिला मार्टिन नामधेस्याय सा कुटुम्बस्यायां डिम्पल वीजी नामधेस्याय सा कुटुम्बस्यायां दासैजाक नामधेस्याय सा कुटुम्बानां लीलाजाट नामधेस्याय सा कुटुम्बस्यायां स्वभ्रातृकानां नेत्रदेशपाण्डे गोत्रोद्भवस्यायां सर्वस्यावृज्यतं कश्यप गोत्रोद्भवस्यायां नेत्रादेशपाण्डे नामधेस्याय सा कुटुम्बस्याय स्वभ्रातृकानां मोट्गिल गोत्रोद्भवस्याय नंदिनी मिश्रा नामधेस्याय उत्तराभाद्र नक्षत्रयुक्तायां मीनराशिवशात् अन्य अद्वितीय मिश्रा नामधेस्याय मखा नक्षत्रयुक्तायां सिंहराशिवशात् नवनीत मिश्रा नामधेस्यायां वृश्चिक राशिवशात् सत्यनारायण दूते नामधेस्याय सा कुटुम्बस्यायां जयंती दूते नामधेस्याय सा कुटुम्बस्यायां स्वभ्रातृकानां विश्वामित्र गोत्रोद्भवस्यायां संतोष यशस्वी नामधेस्याय पूर्वाफल्गुनी नक्षत्रयुक्तायां सिंहराशिवशात् विष्णु गोत्रोद्भवस्य शोभिता नामधेस्याय श्रवणा नक्षत्रयुक्तायां मकर राशिवशात् कौशिक गोत्रोद्भवस्य ऋषन् तेजुका नामधेस्याय वृश्चिक राशिवशात् देवी भरद्वाज नामधेस्याय गोत्रोद्भवस्य अनुकूल नामधेस्याय कृत्तिका नक्षत्रयुक्तायां वृषभ राशिवशात् आशीष भट्ट नामधेस्याय
शतभिषा नक्षत्रयुक्तानां कुम्भराश्योषात् विश्वामित्रगोत्रोद्भवस्यायां सन्तोष यशस्नामधेयस्यायाः पूर्वा फल्गुनी नक्षत्रयुक्तायां सिंहराश्योषात् भार्गवसगोत्रोद्भवस्यायां नरेन भार्गव नामधेयस्यायाः चित्ता नक्षत्रयुक्तायां कन्या राश्योषात् सहकुटुम्बस्यायां सभ्रातृकानां सर्वस्याभिरुज्यतं शिवगोत्रोद्भवस्य सचिन हिरण्यमत्नामधेयस्यायाः मृगशिरा नक्षत्रयुक्तायां वृषभराश्योषात् कश्यपगोत्रोद्भवस्यायां कर्काटकराश्योषात् हर्षविषयं सखाबालानामधेयस्यायाः कर्काटकराश्योषात् पशुपुलेटिगोत्रोद्भवस्यायां तोटपुल्लाराव नामधेयस्यायाः तोटरमादेवी नामधेयस्यायाः तोटरविबाबु नामधेयस्यायाः सहकुटुम्बस्यायां परिजज्जगोत्रोद्भवस्यायां कोण्डूरु प्रसाद नामधेयस्यायाः पूर्वाषाढ़ नक्षत्रयुक्तायां धनुस्सुराश्योषात् कश्यपगोत्रोद्भवस्यायां डॉक्टर अनवस्य गुलाब सिंह पल्लवी नामधेयस्यायाः सहकुटुम्बस्यायां रघुकुलगोत्रोद्भवस्यायां विनिपोतु गणपति नामधेयस्यायाः पूर्वाभाद्र नक्षत्रयुक्तायां सिंहराश्योषात् कागिरागोत्रोद्भवस्यायाः प्रसाद नामधेयस्यायाः मकरराश्योषात् कनकदुर्गा नामधेयस्यायाः सहकुटुम्बस्यायां विष्णुगोत्रोद्भवस्य वि मुनिरत्नम्मा नामधेयस्यायाः मखा नक्षत्रयुक्तायां सिंहराश्योषात् कृष्णमूर्ति नामधेयस्यायाः मृगशिरा नक्षत्रयुक्तानां मिथुनराश्योषात् वेंकटशिवप्रसाद नामधेयस्य मृगशिरा नक्षत्रयुक्तायां वृषभराश्योषात् सहकुटुम्बस्यायां शाण्डिल्यगोत्रोद्भवस्यायां शुभं परचुरे नामधेयस्यायाः धनिष्ठा नक्षत्रयुक्तायां मकरराश्योषात् श्रद्धापरेख नामधेयस्यायाः पूर्वाभाद्रा नक्षत्रयुक्तायां कुम्भराश्योषात् सहकुटुम्बस्यायां कश्यपगोत्रोद्भवस्यायां वीणा नामधेयस्यायाः शतभिषा नक्षत्रयुक्तायां कुम्भराश्योषात् सचिन्नामधेयस्यायाः शतभिषा नक्षत्रयुक्तायां कुम्भराश्योषात् तत्सहकुटुम्बस्यायां ठाकुरेलगोत्रोद्भवस्यायां सुजय प्रताप सिंह नामधेयस्यायाः कुम्भराश्योषात् सकलदोषपरिहारार्थं भारद्वाजगोत्रोद्भवस्यायां राजगोपाल नामधेयस्यायाः पूर्वाभाद्र नक्षत्रयुक्तायां मीनराश्योषात् सहकुटुम्बस्यायां सेट्टिलगोत्रोद्भवस्यायां चंद्रशेखर तुंगला नामधेयस्यायाः सिंहराश्योषात् अखिल तुंगाल नामधेयस्यायाः अश्विनी नक्षत्रयुक्तायां मेषराश्योषात् कृष्णकिशोर नामधेयस्यायाः श्रवणा नक्षत्रयुक्तायां मकरराश्योषात् वेंकटगायत्री नामधेयस्यायाः हस्ता नक्षत्रयुक्तायां कन्याराश्योषात् ऐडिबालगोत्रोद्भवस्य नागयशस्वी लक्ष्मी नामधेयस्यायाः ज्येष्ठा नक्षत्रयुक्तायां वृश्चिकराश्योषात् ऐडिबालगोत्रोद्भवस्यायां लौक्यश्रीवल्ली नामधेयस्यायाः भरणी नक्षत्रयुक्तायां मेषराश्योषात् ऐडिबालगोत्रोद्भवस्य वेंकटगायत्री नामधेयस्य हस्ता नक्षत्रयुक्तायां कन्याराश्योषात् सहकुटुम्बस्यायां सभ्रातृकानां कश्यपगोत्रोद्भवस्य पृथ्वीराजुनिर्दवोलु नामधेयस्यायाः अनुराधा नक्षत्रयुक्तायां वृश्चिकराश्योषात् माणिक्याल राजुनिर्दवोलु नामधेयस्यायाः धनिष्ठा नक्षत्रयुक्तायां कुम्भराश्योषात् अच्छमाम्बा नामधेयस्यायाः सहकुटुम्बस्यायां भरतवर्मा निर्दवोलु नामधेयस्यायाः पूर्वाषाढ़ नक्षत्रयुक्तायां धनुस्राश्योषात् स्नेहा भरत नामधेयस्यायाः कुम्भराश्योषात् तत्सहकुटुम्बस्यायां सभ्रातृकानां सर्वस्यावृज्यतं शिवगोत्रोद्भवस्यायां नलिनी आर नामधेयस्यायाः अनुराधा नक्षत्रयुक्तायां वृश्चिकराश्योषात् एम रामो नामधेयस्यायाः तत्सहकुटुम्बस्यायां ते पेंडा नामधेयस्यायाः सहकुटुम्बस्यायां आर संतोष नामधेयस्यायाः सहकुटुम्बस्यायां सभ्रातृकानां समस्त कुटुंब सौख्यारोग्यसिद्ध्यर्थं शिवगोत्रोद्भवस्य अंबिका नाम्नीनां शिवगोत्रोद्भवस्य तनुश्री चाकुण्डे नामधेयस्य शिवगोत्रोद्भवस्य तनुश्री चाकुण्डे नामधेयस्य तुलाराशो जातस्य मधुकर चाकुण्डे नामधेयस्य सिंहराशो जातस्य नंदा चाकुण्डे नामधेयस्य वृश्चिकराशो जातस्य सहकुटुम्बानां सबान्धवानां क्षेमस्थैर्यधैर्यवीर्य विजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं इष्टकाम्याभिवृद्ध्यर्थं पुत्रपौत्राभिवृद्ध्यर्थं राजद्वारे राजमुखे सर्वदा दिग्विजयता फलसिद्ध्यर्थं यजमानस्य जन्मराशिवशात् नामराशिवशात् जन्मनक्षत्रवशात् नामनक्षत्रवशात्
जन्मलग्नवशात् नामलग्नवशात् जन्मांसवशात् नामांसवशाच्च महादशा अंतर्दशा अंतरांतर्दशा सूक्ष्मदशा विदशा प्राणदशावशात् षड्बलवेधवशात् गोचार वेधवशात् वामवेधवशात् त्रिविधा शास्त्रोक्तवेधवशात् कालचक्रवशात् सर्वतो भद्रचक्रवशात् च ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तैस्तैः क्रियमाण करिष्यमाण सूचित भावित दुष्टारिष्टपरिहार द्वारा क्षिप्रमेव आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं ये ये ग्रहाः शुभस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त आनुकूल्यता शुभफलावाप्त्यर्थं शुभ एकादश स्थान शुभफलावाप्त्यर्थं विशेषतः श्री सर्पराजदेवता अधिष्ठान देवता श्री वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवता अनुग्रह कटाक्ष वीक्षण फल सिद्धि द्वारा समस्त जनेषु आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं सत्संतान सकल सौभाग्य नित्य शुभ परंपरा अवाप्त्यर्थं शीघ्रमेव पाणिग्रहण योग्यता सिद्ध्यर्थं समस्त राहु केतु दोष पीड़ा परिहार पूर्वक काल सर्प दोष निवारण पूर्वकम आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम अन्योन्य ब्राह्मण सहायेन काल सर्प शांति मखाख्यैः कर्मणि नवनाग देवता पूजाख्यं कर्म करिष्यमानः आदौ निर्विघ्नेन परिसमाप्त्यर्थं श्री गौरी गणाम्बिका देवता पूजाख्यं कर्म करिष्ये तदंग कलशाराधनं करिष्ये कलशं गंधपुष्पाक्षतैरभ्यर्च्य कलदस्योपरि हस्तं निधाय कलदस्य मुखे विष्णुः कंठे रुद्रस्समाश्रितः मूले तत्र ब्रह्मा मध्ये मातृगणात्मः कुक्षौ दुधाग्रः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो हि धर्मणः अंगे आ कलशे एजुधावति पवित्रे परिहिच्यते उक्तैर्यज्ञेषु वर्धते आपो वा इदगुं सर्वं विश्वा भूतान्याप प्राणाप आप पशव आपो नमापो अमृतमापः सम्राडापो विराडाप स्वराडाप छन्दागुष्यापो ज्योतिगुष्यापो योगुष्याप सत्यमाप सर्वा आपो भूर्भुवः स्वराप ओम गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदा सिंधु कावेर्योजलेऽस्मिन् सन्निधिं कुरु कावेरी तुंगभद्रा कृष्णवेणी च गौतमी भागीरथी प्रविख्याता पंचगंगा प्रकीर्तिताः आयान्तु श्री महागणाधिपति देवता पूजार्थं दुर्दक्षेकारकाः कलशोदकेन पूजा द्रव्याणि संप्रोक्ष्य देवं संप्रोक्ष्य आत्मानं च संप्रोक्ष्य ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद महागणाधिपतये नमः स्थिरो भव वरदो भव सुमुखो भव दुःप्रसन्नो भव अभिमुखो भव स्थिरासनं कुरु धियानं लक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणवच्छुतम् आविर्भूतं च तुष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने जपतुताय श्रीवरदमूर्तये नमो नमः तदंग अस्मिन् बिम्बे प्राणप्रतिष्ठापनं करिष्ये असुनीते पुनरस्माद् प्राणविहनो देहि भोगं जोगपश्येम सूर्यमुच्चरन्तमन्मते मृळयानस्वस्ति अमृतं वै प्राणामृतमाप प्राणानेव यथा स्थानमुपह्वयते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु अस्मिन् हरिद्रादिबिम्बे साङ्गं सायुधं सवाहनं सशक्तिपत्नी पुत्रपरिवारसमेतं महागणाधिपतिमावाहयामि स्थापयामि पूजयामि तदंग श्री महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि स्नपयामि ओम आपोहिष्ठावयो भवस्थान ऊर्जे दधातन महेरणायज्ञे योवश्वतमोरतस्य भादयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्रियादिन्वदा आपो दिनयधाजनः महागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रम् अभिवस्त्र आत्मदनान्यर्चामि धेनो पूयमाना अभिचन्द्रा वर्तवेनो हिरण्याभिष्ठान्नधिनो देवसोम महागणाधिपतये नमः वस्त्रार्धे अक्षतान् समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्सहजं पुरस्तात् आयुष्यमग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं फलमस्तु तेजः महागणाधिपतये नमः उपवीतार्धे अक्षतानि समर्पयामि गन्धद्वारान्तराधर्षां नित्यपुष्टाङ्करेशिनीं
ఈశ్వరీం సర్వభూతానాం తామిహోమస్మయం శ్రియం మహాగణాధిపతయే నమః శ్రీగంధాది హరిద్రాది కుంకుమ విలేపనం సమర్పయామి అక్షతైః పూజయామి పుష్పైః పూజయామి ఓం సుముఖాయ నమః ఓం ఏకదంతాయ నమః ఓం కపిలాయ నమః ఓం గజకర్ణికాయ నమః ఓం లంబోదరాయ నమః ఓం వికటాయ నమః ఓం విఘ్నరాజాయ నమః ఓం గణాధిపాయ నమః ఓం ధూమకేతవే నమః ఓం గణాధ్యక్షాయ నమః ఓం ఫాళచంద్రాయ నమః ఓం గజాననాయ నమః ఓం వక్రతుండాయ నమః ఓం శూర్పకర్ణాయ నమః ఓం హేరంబాయ నమః ఓం స్కంధపూర్వజాయ నమః ఉమాపుత్రాయ నమః కుమారగురవే నమః సర్వసిద్ధిప్రదాయకాయ నమః మహాగణాధిపతయే నమః నానావిధ పరిమళ పత్ర పుష్పాక్షతాని సమర్పయామి తదంగ ధూపమాఘ్రాపయామి ధూపం ధూరసి ధూర్వధూర్వంతం ధూర్వతయోస్మాన్ ధూర్వసితం ధూర్వయం వయం ధూర్వామస్వం దేవానామః అలంకృత్య దేవానామః ఇది ధూపమాఘ్రాపయామి సాధ్యమేకార్హన్యుక్తం వనిహినా యోజితం ప్రియం గృహాణ మంగళం దీపం త్రైలోక్యతివిరామః భక్త్యా దీపం ప్రయచ్ఛామి దేవాయ పరమాత్మనే త్రాహి మాం నరకాద్ఘోరాత్ దివ్యజ్యోతిర్నమోస్తుతే సమర్పయామి నైవేద్యం గాయత్ర్యా సంప్రోక్ష్య భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ అతంత్వా సత్యేన పరిహించామి అమృతమస్తు అమృతోపస్థర నమసి మహాగణాధిపతయే నమః అవతరార్థే కదలీఫలాపహారాన్ని నివేదయామి ఓం ప్రాణాయ స్వాహ ఓం అపానాయ స్వాహ ఓం యానాయ స్వాహ ఓం ఉదానాయ స్వాహ ఓం సమానాయ స్వాహ బ్రహ్మణే స్వాహ మధ్యే మధ్యే పానీయం సమర్పయామి అమృతాపిధానమసి ఉత్తరా పూర్ణదర్పయం హస్తో ప్రక్షాళయాం పాదో ప్రక్షాళయామి శుద్ధ ఆచమనీయం సమర్పయామి పూగీఫలేస్ස కర్పూరేణ నాగవల్లిదలేయుధం ముక్తాచూర్ణధమాయుక్తం తాంబూలం ప్రతిగృహ్యతాం తాంబూలశ్రవణం సమర్పయామి తాంబూలశ్రవణానంతరం శుద్ధ ఆచమనీయం సమర్పయామి అధ నీరాజనం ఓం ఓం సమ్రాజం చ విరాజం చ విశ్వేర్యాజనో గృహే లక్ష్మీరాష్ట్రస్యాముఖేతయామాసకం ప్రియామసే హిరణ్యపాత్రం మధో పూర్ణం దదాతి మధవ్యోసానీతి ఏకథా బ్రహ్మణముపహరతి ఏకథైవ యమాన ఆయుస్తేజో దధాతి సంతతశ్రీరస్తు సమస్తమంగళాని భవంతు నిత్యశ్రీరస్తు నిత్యమంగళాని భవంతు స్వామినేన కర్పూరానంద మంగళ దివ్య నీరాజనం దర్శయామి నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి నమస్కరోమి జై బలో గజానంద మహారాజ్ కీ జై నమః పార్వతీపతయే హర హర మహాదేవ హర సుముఖశ్చేకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటో విఘ్నరాజో గణాధిపః ధూమకేతుర్గణాధ్యక్షం బాలేంద్రో గజాననః వక్రతుండ శూర్పకర్ణో హేరంబస్కంధపూర్వజః షోడశైతాది నామాని పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతిః ప్రచోదయాత్ మహాగణాధిపతయే నమః పాదారవిందయోః వేదోక్త దివ్య స్మరణ మంత్ర పుష్పాంజలితహిత భావయ ఆత్మప్రదక్షిణ నమస్కారాంజలిం సమర్పయామి పునః పూజాం కరిష్యే ఛత్రవాచ్ఛాదయామి చామరాభ్యాం విజయామి నృత్యం దర్శయామి గీతం శ్రావయామి వాద్యం ఘోషయామి ఆందోళికానారోహయామి అశ్వానారోహయామి గజానారోహయామి సింహానారోహయామి సమస్త రాజోపచార దేవోపచార భక్తిపచార శక్తిపచార మంత్రోపచార తంత్రోపచార పూజాం సమర్పయామి యస్య స్మృత్యాద్ నామోక్త్యాద్ అపః పూజాక్రియాదిషు న్యూనం సంపూర్ణతాం యద్యో వందే తమచ్యుతం మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిప యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తుతే అనయా ధ్యానావాహన షోడశోపచార పూజయా భగవాన్ సర్వాత్మకః సర్వం శ్రీ పరమేశ్వర ప్రసన్నా వరదా భవతు ఏతత్ఫలం విఘ్నేశ్వరార్పణమస్తు
सहस्रपरमा देवी हितमूला हिताङ्कुरा सर्वगुं हरतु मे पापं दूर्वादु स्वप्ननाशनि शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति यज्ञेन यज्ञमयजन्त देवातानि धर्माणि प्रथमान्यासन् तेनागं महिमानस्यन्ते प्रपूर्वे साध्यात् सन्ति देवाः महागणाधिपतये नमः यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च स्वाहा केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः द्विपरिवृज्य सकृतु भस्पृश्य सव्यं पानिं पादो प्रोक्ष्य हृदयमालभ्या पूर्वोत्तर एवं गुणविशेषविशिष्टायां शुभविधौ परमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं पुरसङ्कल्पानुसारेण तदङ्गादित्यादि नवग्रहाराधनम् इन्द्रादिष्टदिक्पालक गणेशादि पंचलोकपालक देवता प्रधान देवता वाहनं करिष्ये ओम आकृष्णे नरजता वर्तमानो निवेशयन् अमृतमर्त्यं च हिरण्येन सवितारथेन देवो याति भुवनानि पश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदम् अस्य यज्ञं सुकृतं कद्रुद्राय प्रजेतते मेषश्चमायकम्प्यते ओचे मशन्तमकुं हृदे अधिदेवता प्रत्ययदेवता सहिता मध्ये वर्तुलाकारमण्डले सूर्यग्रहमावाहयामि स्थापयामि पूजयामि ओम आप्यायस्व समेत ते विश्वतः सोमवृष्टियं भवावाजस्य संगते अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषज अग्निं च विश्वशम्भवमापश्च विश्वभेषजीः गौरी विमायसलिलाळितक्षत्येकपदे द्विपदी साचष्पदी अष्टापदी नवपदी बभूवुते सहस्राक्षरा परमेभ्यो मन्न अधिदेवता प्रत्ययदेवता सहित सूर्यग्रहस्य आग्नेय दिग्भागे चतुरस्राकार मंडले भगवन्तं चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि अग्निर्मूर्धा दिवः कगुत्पदे पृथिव्या अयम् अपागुं रेतागुं सृजिन्मति योना पृथिविभवानुक्षरा निवेशनि यच्छान सर्वसप्रधाः क्षेत्रस्य पतिना वयगुं हितेनेव दयामसि कामश्वं भोजयित्वासनो मृडातीदृशे दक्षिण दिग्भागे सूर्यग्रहस्य दक्षिण दिग्भागे त्रिकोणाकार मंडले भगवन्तम् अंगारग्रहमावाहयामि स्थापयामि पूजयामि उद्बुध्यस्वाग्ने प्रजागृह्येन विष्टापूर्तेदगुं त्रजेथा मजञ्च पुनः कुन्वद्गुस्वापितरञ्जिवान् मन्वातागुं सीत्वैतं तमेतम् इदं विष्णुचक्रमे त्रेधाधे पदं समूढमस्य भागुं सुरे सहस्रधेनुषा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वादित्यस्तजाङ्गलम् अधिदेवता प्रत्ययदेवता से सूर्यग्रहस्य ईशान्य दिग्भागे बाणाकार मण्डले भगवन्तं बुधग्रहमावाहयामि स्थापयामि पूजयामि बृहस्पते अत्यन्तर्यो अर्हाद्युमद्विभाति क्रतु मज्जनेषु यद्दीदैश्चवधर्त प्रजातस्वादु द्रविणं देहि चित्रम् ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितीयपदसुरुचो वेणावः स बुद्धिनया उपमास्य विष्टास्तस्य जोनिमहतस्य विवः इन्द्रं वो विश्वतत्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः देवता प्रत्यय देवता से सूर्यग्रहस्य उत्तरदिग्भागे दीर्घचतुरस्राकार मंडले भगवन्तं बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि शुक्रं ते अन्यद्यदन्ते अन्यद्विजरूपे अहनित्यो निवासी विश्वाहे मायावदुत्पधावो भद्राते पूजनिहरातिरस्तु इन्द्राणि मातुनारि सुपत्नी महामश्रवं नह्यस्या अपरञ्जरसा परते पतिः इन्द्रमरुत्पहि पाहि स्वमञ्जधाचार्याते अभिवस्तुतस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति कवयस्तु यज्ञाः अधिदेवता प्रत्ययदेवता से सूर्यग्रहस्य प्राग् दिग्भागे पंचकोणाकार मंडले भगवन्तं शुक्रग्रहमावाहयामि स्थापयामि पूजयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः शम्भातो मातरमावस्यः यमाय सोमगुं हृदयमाय जुहुता हविः यमगुं यज्ञो गच्छत्यग्निदूतो अरङ्कृतः प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तभयगुस्याम पतयोरजीनाम् अधिदेवता प्रत्ययदेवता से सूर्यग्रहस्य पश्चिम दिग्भागे धनुराकार मंडले भगवन्तं शनेश्वरग्रहमावाहयामि स्थापयामि पूजयामि कयानश्चित्र आभवदूते सदारुधस्सखाः कयादनिष्ठया भूता आयङ्गौ पृष्ठिरग्रमीदधनन्मातरं पुनः पितरं च प्रियं स्वः नमो सर्पेभ्यो ये के च पृथिवी वनो ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः अधिदेवता प्रत्यय देवता से सूर्यग्रहस्य नैऋत्य दिग्भागे शूर्पाकार मंडले भगवन्तं राहुग्रहमावाहयामि स्थापयामि पूजयामि केतुं कृण्वन् अकेतवे पेशोरया पेशसे समुषद्भिर्जायथाः
తమస్మే చిత్రక్షేత్రమయోధాం చంద్రన్ రజిం పురవీరం బృహంతం చంద్రచంద్రాభిర్గృణుతే యువస్వ బ్రహ్మా దేవానాం పదవే కవీనాం నిర్విప్రాణాం మహిషో మృగానాం తేనో గృధ్రానాగుత్పథే దర్వనానాగుం సోమః పవిత్రమత్యేతి హే భన్న దేవతా ప్రత్యయ దేవతా హే సూర్యగ్రహస్య వాయువ్య దిగ్భాగే ధ్వజాకార మండలే భగవంతం కేతుగణమావాహయామి స్థాపయామి పూజయామి కలశే ఓం ఇంద్రం వో విశ్వస్పరిహవామహే జనేభ్యః అస్మాకమస్తు కేవలః ప్రాగ్దిగ్భాగే దిక్పాలకమావాహయామి అగ్నిం దూతం ప్రణేమహే హోతారం విశ్వవేదం అస్య యజ్ఞదుర్గతం ఆగ్నే దిగ్భాగే అగ్నిదిక్పాలకమావాహయామి యమాయ సోమకుం ధృతయమాజుతాహవిః యమగుంహ యజ్ఞో గచ్చత్ యజ్ఞదూతో అలంకృతః దక్షిణ దిగ్భాగే యమం దిక్పాలకమావాహయామి మోచనః పరః నిరుద్రద్రహణ ఆబద్ధేత్ పదేశ్చతుష్టయా సహ నైరుదిగ్భాగే నిరుతం దిక్పాలకమావాహయామి ఇమం మే రుణశ్రీహవ మధ్యాజనుడయ త్వామవస్యురాజగే పశ్చిమ దిగ్భాగే రుణం దిక్పాలకమావాహయామి తవ వాయముదస్పతే త్వష్టర్జామాతరద్భుతః అవాంస్యావృణీమహే వాయు దిగ్భాగే వాయుం దిక్పాలకమావాహయామి సోమో ధేనుగుం సోమో అర్వంతమాశుగుం సోమో వీరంకర్మణ్యం దదాతు సాధన్యం దత్స్యగుం సభేజం పితుశ్రవణం యో దదాశస్మై ఉత్తర దిగ్భాగే కుబేరం దిక్పాలకమావాహయామి సమీషా ఆనంజగతస్థస్తు శస్పతిం ధియం జన్మమసే హూమహే వయం పూషా నో యథా వేద సాపథద్రుధే రక్షిత పారుదబ్ధ స్వస్తయే ఈశాన్య దిగ్భాగే ఈశాన్య దిక్పాలకమావాహయామి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిస్సేదసాదనం గణపతిం లోకపాలకమావాహయామి ఓం జాతవేదదేతురవావస్వపరాతి యతోడదః దివేదః తనః పరుషద దుర్గా విశ్వా నావేవ దింధురితాత్యగ్నిః దుర్గాం లోకపాలికాం ఆవాహయామి ఓం క్షేత్రస్య పతినా వయగుం హితేనే వదయామసి గామశ్వపోజే త్రివాదనో మృడాతి దృశే ఏ క్షేత్రపాలకమావాహయామి వాస్తో ఓష్పదే ప్రతిజాని హిస్మాన్ స్వావేషో అనమీమో భవానః యత్వేమహే ప్రతితన్నోధ్యత్వజన్మనేధిపదేశంచతుష్పదే వాస్తు పురుషమావాహయామి యత ఇంద్ర భయామహే తతో నో భయం కృధే మఘవం చిక్షితపతన్నమూతయే విద్విషో వివృధో జహీత్ వస్తిదా విషస్పతిర్వృత్రః వివృధో వశిః విషేంద్రః పుర ఏతునస్పస్థితా అభయంకరః అభయంకరం లోకపాలకమావాహయామి త్ర్యంబకం దిజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోరముక్షేయమామృతాతు త్ర్యంబకమావాహయామి మండపస్థావాహితాభ్యः సర్వాభ్యో దేవతాభ్యో నమః స్థిరో భవ వరదో భవ సుముఖో భవ దుఃప్రసన్నో భవ అభిముఖో భవ స్థిరాసనం కురు ధ్యానం రక్తాంబోధిస్తపోతోళ్ళసరోజాధిరూఢాకరాబ్జైః పాశంకోదండమిక్షోద్భవమణిమప్యంకుశం పంచబాణాన్ బిభ్రానా సృక్కపాలం త్రిణేన లసితా పీనవక్షోరుహాడ్య దేవీ బాలార్కవర్ణా భవతు సుఖకరే ప్రాణశక్తిః పరాణః ఓం ఆం హ్రీం క్రోం ఇరళవతశతః ఓం ప్రాణాః ఇహ ప్రాణాః జీవః ఇహ జీవః సర్వేంద్రియాణి వాంగ్మనశ్చక్షుశ్రోత్రజిహ్వాఘ్రాణరేతో బుద్ధ్యాదీని సుఖంజిరం తిష్టంతు స్వాహా తదంగమండపస్థావాహితాభ్యः సర్వాభ్యో దేవతాభ్యో నమః ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆసనం సమర్పయామి పాదయోః పాద్యం సమర్పయామి హస్తయోః అర్ఘ్యం సమర్పయామి ముఖే శుద్ధ ఆచమనీయం సమర్పయామి స్నపయామి ఆపోహిష్టామయో భువస్థాన ఊర్జే దధాతన మహేరణ యజ్ఞసే యోవ శివతమోరధస్తస్య భాజయతే హనః తస్మా అరంగమామవో యస్య క్షయాయ జిన్మధ ఆపో జనయథా జనః ఆపో జనయథా జనః శుద్ధోదక స్నానం సమర్పయామి స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి వస్త్రం అభివస్త్రాత్ వదనాంజర్షాభిధేను తుదుఘ పూయమానః అభిచంద్రాభర్తవేనో హిరణ్యాభిశ్వాన్ దధిర్ దేవసోమ వస్త్రయుగ్మం సమర్పయామి యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేరిత్సహజం పురస్తాతు ఆయుష్యమగ్రియం ప్రతిముంచ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః యజ్ఞోపవీతార్థే కృతార్థం సమర్పయామి గంధద్వారాం గ్రాధర్షాణ్యపుష్టాంగరీషిణీం ఈశ్వరీం సర్వభూతానాం తామిహోపహ్వయేష్యం శ్రీగంధాన్ ధారయామి ఆజనేతే పరాజనే దూర్వ ఆరోహం తు పుష్పిణీః తదాచ పుండరీకాణముద్రస్య గృహాజిమే అలంకరణార్థే అక్షతాన్ సమర్పయామి అక్షతైః పూజయామి పుష్పైః పూజయామి ఓం ఆదిత్యాయ నమః ఓం సోమాయ నమః ఓం మంగళాయ నమః ఓం బుధాయ నమః ఓం బృహస్పతయే నమః ఓం శుక్రాయ నమః ఓం శనీశ్వరాయ నమః ఓం రాహవే నమః ఓం కేతవే నమః ఓం ఇంద్రాయ నమః ఓం అగ్నయే నమః ఓం యమాయ నమః ఓం నిరుతయే నమః ఓం వరుణాయ నమః ఓం వాయవే నమః ఓం కుబేరాయ నమః ఓం ఈశానాయ నమః మండపస్థావాహితాభ్యः సర్వాభ్యో దేవతాభ్యో నమః గణపతయే నమః దుర్గాయై నమః
क्षेत्रपालकाय नमः वास्तुपुरुषाय नमः अभयंकराय नमः मृत्युंजयाय नमः मंडपस्थावाहिताभ्यो सर्वाभ्यो देवताभ्यो नमः इति नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि तदंग धूपमाघ्रापयामि धूपं धूरसि धूर्वधूर्वन्तं धूर्वतं यो अस्मान् धूर्वसितं धूर्वयं वयं धूर्वामस्त्वं देवानामः वनस्पत्योद्भवय दिव्ये नानागन्धे संयुतः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतः मण्डपस्थावाहिताभ्यो सर्वाभ्यो देवताभ्यो नमः धूपमाघ्रापयामि साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं फलेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्पकुंहसः तदंग मंडपस्थावाहिताभ्यः मध्ये तदंग मंडपस्थावाहिताभ्यः सर्वाभ्यो देवताभ्यो नमः नारिकेल शगलपूर्वक कदलीफलान् निवेदयामि ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं ज्ञानाय स्वाहा ओं उदानाय स्वाहा ओं समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृतापिधानमसि उत्तरापौर्णर्पयं हस्तो प्रक्षालयामि पादो प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि पूगीफलैस्तकर्पूरैर्नागवल्लीदलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम् ताम्बूलचर्वणार्थे अक्षतानि समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि वेदाहम् ताम्बूलचर्वणं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि वेदाहमिति नीराजनम् ओं वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुयदास्ते सम्राजं च विराजं चाभिश्रीर्याजनो गृहे लक्ष्मीराष्ट्रस्य या मुखे दया मातकुम्भ्यामते मरण्यपात्रं मधो पूर्णं दधाति मधव्योसानीति एकधा ब्रह्मणमुपहरति एकधैव यजमान आयुस्तेजो दधाति संतत श्रीर समस्त मंगलानि भवन्तु नित्य श्रीरस्तित्य मंगलानि भवन्तु स्वापरेण कर्पूरानंद मंगल दिव्य निराजनं दर्शयामि निराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि श्रीमद्रमारमण गोविंद ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ఆపదముక్కులవాడ అనాథ రక్షక గోవింద నమః పార్వతీపతయే హర హర మహాదేవ హర आदित्याय सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यं प्रचोदयात् पादरत्नयोः वेदोक्त दिव्य सुरमन्त्र पुष्पाञ्जलि पूर्वक भावया आत्मदक्षिण नमस्काराञ्जलिं समर्पयामि चित्रमाच्छादयामि चामराभ्यामि जयामि नृत्यन्तर्शयामि गीतं श्रावयामि वाद्यं घोषयामि आन्दोलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि समस्त राजोपचार देवोपचार भक्तिपचार शक्तिपचार मंत्रोपचार तंत्रोपचार पूजां समर्पयामि अनया ध्यान वाहन षोडशोपचार पूजया भगवान् सर्वात्मकः सर्वं श्री परमेश्वर दुःप्रसन्ना वरदा भवतु एतत् फलं परमेश्वरार्पणमस्तु राजामेद विपरिवृज्या सकृदुपस्पृश्यात् सव्यं पाणिं पादौ प्रोक्ष्य शिरश्चिक्षुषि नासिके श्रोत्रे हृदयमालभ्य पूर्वोक्त एवं गुण विशेष विशिष्टायां शुभ तिथौ तंगा नागदेवताभ्यो नमः इति मंडल पूजाख्यं कर्म करिष्ये ओम गुं गुरुभ्यो नमः ओम गं गणपतये नमः ओम गुं गुरुभ्यो नमः ओम गं गणपतये नमः आधार शक्त्यै नमः मूल प्रकृत्यै नमः आदिकूर्माय नमः अनंताय नमः पृथिव्यै नमः ओम धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ईश्वर्याय नमः अज्ञानाय नमः ओम अवैराग्याय नमः अनैश्वर्याय नमः ओम ओम रं रंजने नमः ओम मायायै नमः ओम कालरात्रे नमः विद्युज्जिह्वाय नमः ओम नमो भगवते सकल गुणाशक्ति युक्ताय योगपीठाय नमः इति मंडले पीठं संपूज्य ओम नमः कामरूपिणे महाबलाय नागाधिपतये अनंताय स्वाहा श्री नागराजमूर्तये नमः तिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव अभिमुखो भव स्थिरासनं कुरु ध्यानं
फनामनिगुणोपेतं तप्तकाञ्चनसन्निभं ध्यायामि पन्नगाधीशं पातालतलसंस्थितम् इति ध्यात्वा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् प्रभोविं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् आगच्छ सर्वनागेन्द्र जगदानन्दकारक आवाहनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यताम् भुजङ्गेशाय विद्महे सर्पराजाय धीमहि तन्नो नागः प्रचोदयात्। नागराज भगवन् आगच्छ ओम आवाहयामि इति प्रसन्नार्घ्यं समर्पयामि। ओम भूर्भुवस्वः तदङ्गा प्राक्कलशे प्राक् ओम भूर्भुवस्वः सर्पाय नमः सर्पमावाहयामि। आग्नेयां भूर्भुवस्वः अनन्ताय नमः अनन्तमावाहयामि। ओम ओम दक्षिणायां शेषाय नमः शेषमावाहयामि। नैऋत्यां कपिलाय नमः कपिलमावाहयामि। ओम प्रतीच्यां नागाय नमः नागमावाहयामि। वायव्यां कालये नमः कालीमावाहयामि। ओम उदीच्यां शङ्खपालाय नमः शङ्खपालमावाहयामि। ईशान्यां भूधराय नमः भूधरमावाहयामि। सर्वान् सर्पान् महाभागान् अनन्तादींश्च पुत्रदान मण्डले आवाहेन्द्रान् ध्यायामि सुरपूजितान् इति ध्यात्वा आवाहयेत्। ओम निघृष्येर्वसमायुतैः वेङ्कटेशन् निघृष्येर्वसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रदुः अग्निर्बिभ्राश्च वदनः वायुष्वेसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेरुचरास्तव भूर्भुवस्वः अनन्ताय नमः अनन्तमावाहयामि। वामकये नमः वासुकये नमः वासुकीमावाहयामि। शेषाय नमः शेषमावाहयामि। तक्षकाय नमः तक्षकमावाहयामि। पणिन्यै नमः पणिमावाहयामि। दंष्ट्राल्यै नमः दंष्ट्राल्यैमावाहयामि। वृषल्पाय नमः भीषणीमावाहयामि। भ्रामर्यै नमः भ्रामरीमावाहयामि। ओम फेनोद्गार्ये नमः फेनोद्गारीमावाहयामि। कालरात्र्यै नमः कालरात्रीमावाहयामि। यमजिह्वायै नमः यमजिह्वामावाहयामि। कुमुद्वत्यै नमः कुमुद्वतीमावाहयामि। विद्युज्जिह्वायै नमः विद्युज्जिह्वामावाहयामि। काल्यै नमः कालीमावाहयामि। दूत्यै नमः दूतीमावाहयामि। यमदूत्यै नमः यमदूतीमावाहयामि। सर्पेभ्यो नमः सर्पानावाहयामि। अशेषिभ्यो नमः अशेषिवामावाहयामि। जवरायै नमः जवरमावाहयामि। दुराष्ट्राय नमः दुराष्ट्रमावाहयामि। इरावते नमः इरावतीमावाहयामि। तत्काल्यै नमः तत्कालमावाहयामि। शिखायै नमः शिखमावाहयामि। अतिशिखायै नमः अतिशिखमावाहयामि। ओम नागपार्षादिभ्यो नमः नागपार्श्वमावाहयामि। इंद्राय नमः इंद्रमावाहयामि। अग्नये नमः अग्निमावाहयामि। यमाय नमः यममावाहयामि। निरुतये नमः निरुतिमावाहयामि। वरुणाय नमः वरुणमावाहयामि। वायवे नमः वायवमावाहयामि। सोमाय नमः सोममावाहयामि। ईशानाय नमः ईशानमावाहयामि। देवगणेभ्यो नमः देवगणमावाहयामि। असुरगणेभ्यो नमः असुरगणानावाहयामि। गंधर्वगणेभ्यो नमः गंधर्वगणानावाहयामि। यक्षगणेभ्यो नमः यक्षगणानावाहयामि। पितृगणेभ्यो नमः पितृगणामावाहयामि। नागणेभ्यो नमः नागगणमावाहयामि। राक्षसगणेभ्यो नमः राक्षसगणमावाहयामि। ओम पुरुष एवेदकुं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्येजानः इदन्नेनातिरोहति। सर्वरत्नसमायुक्तं सुवर्णपरिशोभितम् आसनं सर्पराजाय अर्पयामि महात्मने इति नवरत्नखचित हेमसिंहासनं समर्पयामि। एतावानस्य महिमा अतोज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि मौक्तिकैः तण्डुलश्चैव फलोदकसमतमं पाद्यं गृहाण सर्पेश भक्ताभीष्टदसम्पदा। नागराजाय नमः इति पादयोः पाद्यं समर्पयामि। त्रिपादोर्ध्वबुधैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जग्रामतु साधनानशने मही। कीतकी गन्धसंयुक्तैः अक्षतैः प्रतिगृह्यताम् अर्घ्यं दत्तं महानाग प्रसन्नो वरदो भव इति हस्तयोः अर्घ्यं समर्पयामि।
तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः नमस्ते देव देवेश नमस्ते धरणीधर नमस्ते सर्वनागेन्द्र ददाम्याचमनं तव इति आचमनीयं समर्पयामि यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युद्ध शरद्धविः मधुपर्कं गृहाणत्वं दधि मध्वाज्यमिष्टितं नागाधिराज भक्तानां प्रसन्नो वरदो भव मधुपर्कं समर्पयामि अध सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुम् ओम आपोहिष्टावयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो पश्यमत मोरदस्य भाद्यते हनः उषतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षया जिन्मधा आपो दिनयथा जनाः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्नतः तेन देवा अयजन्त साध्यार्जुयश्चये नागराज नमस्तेस्तु नरकार नवतारक ददामि वस्त्रयुग्मं ते गृह्यतां तव दीयतामिति वस्त्रयुग्मं समर्पयामि तस्माद्यज्ञात् सर्वहुतः अजस्साबाणजज्ञिरे छन्दागुंसिजज्ञिरे तस्मात् यजुस्तस्मादजायत सुगन्धं सह कस्तूरी रोचनं कुङ्कुमान्वितं विलेपनं तुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यताम् नागराजाय नमः इति श्रीगन्धान् धारयामि हरिद्राचूर्णादि कुङ्कुमविलेपनं समर्पयामि अक्षतान् सर्वमाङ्गल्य शोभितान् रक्तवर्णकान् अर्पयामि महानाग नमस्ते विश्वधारिणे अक्षतानि समर्पयामि तस्मादश्वा अजायन्त एके चोभयादतः गावो हजग्निरे तस्मात् यजुस्तस्मादजायत मल्लिकादिसुगन्धेदि मालत्यादि विभूधरा मया हृतानि पुष्पानि गृहाण वरदो भव पुष्पाणि समर्पयामि अथाङ्गपूजा सर्पाय नमः पादौ पूजयामि अनन्ताय नमः गुल्फौ पूजयामि शेषाय नमः जङ्घे पूजयामि कपिलाय नमः ऊरू पूजयामि नागाय नमः कटिं पूजयामि गुलिकाय नमः नाभिं पूजयामि शङ्खपालाय नमः उदरं पूजयामि भूधराय नमः हृदयं पूजयामि कर्कोटकाय नमः बाहून् पूजयामि कालीयाय नमः कण्ठं पूजयामि विषायुधाय नमः मुखं पूजयामि सहस्रकर्णाय नमः सहस्राकर्षकाय नमः ललाटं पूजयामि वासुकये नमः शिरः पूजयामि नागराजाय नमः सर्वाण्यङ्गानि पूजयामि ओम तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्नतः तेन देवा अयजन्त साध्यार्जुयश्चये तस्माद्यज्ञात् सर्वहुतः संभृतं पुषदाज्यं पशुगुस्तागुश्चक्रे वाजव्यानो आरण्यान् ग्राम्याश्च ये ओम अथाष्टोऽसितनामभिः पूजयेत् ओम शेषाय नमः ओम अनन्ताय नमः ओम वासुकये नमः सहस्रफणिमण्डिताय नमः भूधराय नमः सर्वकामाय नमः विष्णुतत्पलाय नमः अहीशाय नमः क्षमासमुद्राय नमः पातलावासिने नमः ओम अनासक्तमण्डिताय नमः ओम भक्ताभीष्टप्रदाय नमः ओम रसातलाङ्कृतये नमः सर्वैश्वर्य समायुताय नमः वारुणी दयदयाय नमः देववन्दिताय नमः प्रियदर्शनाय नमः गानप्रियाय नमः गेयकीर्तये नमः गुणपूर्तये नमः त्रियीतये नमः त्रिजिगम्याय नमः अष्टवंशेषाय नमः ओम सनकादिसपण्डिताय नमः नारदस्तुतितं प्रियाय नमः ओम जरामरणवर्जिताय नमः अमराय नमः ओम त्रिदशाध्याय नमः अचलाय नमः शाश्वताय नमः सत्यात्मने नमः सत्यसंकल्पाय नमः सत्यधर्माय नमः सत्यधन्विने नमः ब्रह्मण्याय नमः अष्टवंशेयाय नमः ओम सनकादिसंदिताय नमः ओम ब्रह्मध्येयाय नमः ओम अरिमर्दनाय नमः मुतलिने नमः ओम नायकन्याभिर्वन्दिताय नमः ओम आमुन्दविक्रमाय नमः भुजंगाय नमः ओम कलापूर्णाय नमः पूर्णसद्गुणभूषणाय नमः भूमण्डल सुखोर्धर्त्रे नमः सुखदाय नमः सुखरूपते नमः ओम
अर्जकाभीषदायने नमः ओम स्वर्पयाय नमः ओम शुभार्पणाय नमः हिराब्दिवासाय नमः ओम रत्नभूषणशोभ्याय नमः ओम रङ्काधस्रवाय नमः ओम बडलवासिने नमः ओम बखण्डपतिरे नमः ओम भक्तकल्पद्रुमाय नमः भक्तपाशन्याय नमः महाहिताय नमः कर्कोटकाय नमः शङ्खपालाय नमः कलिवाहनाय नमः विषायुधाय नमः ओम वासुकये नमः नागराजाय नमः इति नानाविध परिमलपत्रपुष्पाक्षतानि समर्पयामि तदङ्ग धूपमाघ्रापयामि धूपं धूरसि धूर्वन्तं धूर्वतं यो अस्मान् धूर्वसितं धूर्वयं वयं धूर्वामस्त्वं देवानामसीति धूपमाग्रापयामि साध्यवेकार्थसंयुक्तं वनेन योजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने राहि मां नरकाद्घोरात् दिव्यज्योतिर्नमोऽस्ते साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं गायत्र्या सम्प्रोक्ष्य भूर्भुवस्वः भूर्भुवस्वः तत्सवितुर्वरेण्यं धियो यो नः प्रचोदयात् अतन्त्वा सत्येन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि नागराजदेवताभ्यो नमः इति समस्तोपहारान् निवेदयामि प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा इति तदङ्ग होमाख्यं कर्म करिष्ये नेत्राचमनं कुर्यात् केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः तिप्परिवृज्यादकृतुवत्पृश्यात् सव्यं पाणिं पादो प्रोक्षतिरसिक्रिहेनात् केश्रोत्रे हृदयमालभ्या पूर्वोक्त एवं गुणविशेषणविशिष्टायां शुभतिथौ परमेश्वरबुद्धिस्य परमेश्वरप्रीत्यर्थं पुरसङ्कल्पानुसारेण यजमानस्य मनसङ्कल्पिता पूर्वसंकल्प प्रकारेण तदंग सर्पशांति हवनाख्यम कर्म करिष्ये तदंग अग्निप्रतिष्ठापनं करिष्ये तत्र अग्नि स्थाप्यते तत्र श्वेतनूलचूर्णेन प्रादेशमात्रं चतुरष्टं स्थण्डिलं कल्पयित्वा तत्र द्वाभ्यां दर्भाभ्यां उल्लिख्य प्राचीपुरदक्षं दक्षिणारम्भमालिखेत् अधो दीजे पुरस्तं पश्चिमारम्भमालिखेत् अवाकरो भिक्ष्या निधाय वह्निम् अग्निं प्रज्वाल्य निधाय वह्निम् निधाय वह्निन्निधाय उत्सिच्यते वोक्षिणतो यथेशं प्राक्तोयमन्यं निदधाति धग्वा यथा बहिस्याश्च परिस्तराणाम् यथा बहिस्याश्च परिस्तराणाम् अग्निमिद्ध्वा भूर्भुवस्वरोमिति अग्निं प्रतिष्ठाप्य चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरो रवीति बहो देवो मर्त्यागुम् आविवेश सप्तहस्तस्य दुःशृङ्गः सप्तजिह्वोद्विशीर्षकः त्रिपाद प्रसन्नवदनः सुखासीन तुतिष्पितः स्वाहां दक्षिणे पार्श्वे देवीं वामे दधां दधा बिभ्रदक्षिणहस्ते शक्तिमन्नं शुभं सोमरं विदिनं वामे घृतपात्रं दुधारयन् मेषारूढं जटाबद्धं गौरवर्णं महोजसं धूमध्वजं लोहिताक्षं सप्तादि सर्वकामदम् आत्माभिमुखमासीनम् एवं ध्यायेतु दाशनम् एष हि देवः प्रतिषोढसर्वाः पूर्वो हि जातः स भूगर्भे अन्तः स विजायमानः निश्चयमानः प्रत्यङ्मुखः तिष्ठति विश्वतो मुखः हे प्राङ्मुखाग्ने मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव यथोक्तजिह्वया हविर्गृहाणा सोदकेन पादिना प्रदक्षिणम् अग्निं परिसमूह्य अग्निमलङ्कृत्य अग्नये नमः अग्निमलङ्कृत्य अग्नये नमः हुतवहाय नमः हुताशरे नमः कृष्णवर्त्मने नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः जातवेदसे नमः अदितेनु मन्यस्व अनुमतेनु मन्यस्व सरस्वतेनु मन्यस्व देवसवितः प्रसूवा एकं त्याज्यपात्राण्यादाय आज्ये निक्षिप्य
అన్న ఆజే ప్రతిఫలీకృత్యా ఏకం ద్వే త్రీణి చత్వారి ఏకం ద్వే త్రీణి చత్వారి ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపవస్సవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత శృణ్వన్నోతిభిः శ్రీరసాదనగ్గు స్వాహా మహాగణాధిపతయ ఇదం నమః పునః ఏకం ద్వే త్రీణి చత్వారి ఓం ప్రణో దేవీ సరస్వతి వాజేభిర్వాజినీవతి ధీనామ విత్రియవతు స్వాహా మహాసరస్వత్యా ఇదం నమః ఏకం ద్వే త్రీణి చత్వారి నమోస్తు సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే ఏ దివితేభ్యః సర్పేభ్యో నమః స్వాహా సర్పరాజాయ ఇదం నమః యథోపదేశం ప్రధానాహుతిర్హుత్వా ఓం తీసుకో ఓం ఇదం విష్ణుచక్రమే త్రేధార్ధే పదం సమూఢమస్య భాగం సురే విష్ణుర్విష్ణుర్విష్ణుర్విష్ణుర్విష్ణు నమో సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే ఏ దివితేభ్యః సర్పేభ్యో నమః స్వాహా ఏ దోరోచనే దివో ఏ వా సూర్యస్య రశ్మిషు ఏషా వక్షసః కృతం తేభ్యః సర్పేభ్యో నమః స్వాహా యా ఇషవో యాతు ధానానాం ఏ వా వనస్పతిగుం రణో ఏవా వటేషు శేరతే తేభ్యః సర్పేభ్యో నమః స్వాహా ఇదగుం సర్పేభ్యో హవిరస్తు దుష్టం ఆశ్లేషా యేషా మనుజంతి చేతః ఏ అంతరిక్షం పృథివీం క్షియంతి తేన సర్పాసో హవమాగమిష్టాః ఏ లోచనే సూర్యస్యాపి సర్పాః ఏ దివం దేవీమను సంచరంతి యేషామాశ్లేషా అనుయంతి కామం తేభ్యః సర్పేభ్యో మధుమజ్జుహోమి స్వాహా నిఘృష్యేర్వసమాయుతైః కారైర్హరిత్వమాపన్నైః ఇంద్రాయాహి సహస్రలుకో అగ్నిర్విభ్రాష్టివదనః వాయుష్వేతకసృకः సంవత్సరో విశోవర్ణైః నిత్యాస్తేర్జరాస్తవా స్వాహా మూలమంత్ర హవనే వినియోగः నమో సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే ఏ దివితేభ్యః సర్పేభ్యో నమః స్వాహా నమో సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే ఏ దివితేభ్యః సర్పేభ్యో నమః స్వాహా నమో సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే ఏ దివితేభ్యః సర్పేభ్యో నమః స్వాహా నమో సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే ఏ దివితేభ్యః సర్పేభ్యో నమః స్వాహా నమో సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే ఏ దివితేభ్యః సర్పేభ్యో నమః స్వాహా నమో సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే ఏ దివితేభ్యః సర్పేభ్యో నమః స్వాహా
नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो एके च पृथिवी मनो ये अंतरिक्षे ये दिव्येभ्यो सर्वेभ्यो नमः स्वाहा
नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो स्वाहा नमो सर्वेभ्यो ये च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा ओम नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा ओम नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो नमः स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो स्वाहा नमो सर्वेभ्यो ये के च पृथिवी मनो ये अंतरिक्षे ये दिवेभ्यो सर्वेभ्यो स्वाहा ओम नमो भू स्वाहा अग्नय इदं नमः भुव स्वाहा वायव इदं नमः सुव स्वाहा सूर्याय इदं नमः ओम गगुं सर्वेभ्यो हविरस्तु जुष्टम् आश्लेषा येषामनुजन्ति चेतः ये अंतरिक्षं पृथिवीं क्षयन्ति तेन सर्पाः सोममागमिष्टा ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषा हरियन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि स्वाहा आश्लेषा नक्षत्रदेवताय इदं नमः ओम इदगुं सर्वेभ्यो हविरस्तु जुष्टम् आश्लेषा येषामनुजन्ति चेतः ये अंतरिक्षं पृथिवीं क्षयन्ति तेन सर्पाः सोममागमिष्टा ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषा हरियन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि स्वाहा इदगुं सर्पे इदं नमः इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्लेषा येषामनुजन्ति चेतः ये अंतरिक्षं पृथिवीं क्षयन्ति तेन सर्पाः सोममागमिष्टा ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषा हरियन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि इदगुं नक्षत्रदेवताय नमः इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्लेषा येषामनुजन्ति चेतः ये अंतरिक्षं पृथिवीं क्षयन्ति तेन सर्पाः सोममागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषा हरियन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि स्वाहा आश्लेषा नक्षत्रदेवताय नमः इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्लेषा येषामनुजन्ति चेतः ये अंतरिक्षं पृथिवीं क्षयन्ति तेन सर्पाः सोममागमिष्टा ये रोचनेस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषा हरियन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि स्वाहा
इदगं सर्भेभिरस्तु जुष्टाम् आश्लेषा येषामणयन्ति चेतः अर्यमाराजते तेन सर्पाः सभमाकर्ष्टाः एरोचने सूर्यस्यापि सर्पः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषान्यन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जोति स्वाहा आश्लेषाय नक्षत्र इदं न ममा भू स्वाहा अग्ने इदं न ममा भुव स्वाहा वायमिदं न ममा भुव स्वाहा सूर्याय इदं न मम सर्वेभ्यो महाजनेभ्यः आश्लेषा नक्षत्र पूर्वका सर्पराज देवता अनुग्रह कटाक्ष वीक्षरा फलसिद्धिरस्तु ओम जातवेदसे सुनवाम सोमवरादेतोदितः दिवेदः सन्नपरुषति दुर्गाणि विश्वानावेव सिन्धुनिर्गाग्निः श्रावण्यवर्णां तपसातुलं तीं भैरोजनीं कर्मफले दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुरभितरसे नमः स्वाहा अग्ने त्वं वारयानव्यो अस्मान् वस्तिभिर्दुर्गाणि विश्वा रोष्ट पृथ्वी बहुरान उर्वी भवातोकाय धनजादशं स्वाहा विश्वानि नो दुर्गः जातवेदस्सिं धन्ननापादुरितादिपर्षे अग्ने त्रिवन्मनसा सुनानोऽस्माकं बोध्यविदातनूनां स्वाहा वृथनाजितगुंसहमानमुग्रमग्निं हुवेम परमात्मदस्तात् तनः परुषति दुर्गाणि विश्वाक्षामद्धेवो नदितात्वग्नि स्वाहा प्रत्योषति कमीड्यो अध्वरेति सनाञ्चहोतानं व्यञ्जनन्ति स्वां चाग्ने तनुवं विप्रयस्मास्मभ्यञ्जतौ भगमाय जस्व स्वाहा गोभिर्दुष्टमहिजोनिषिक्तं तमेन्द्र विष्णोः नागस्य वृष्णमपि सम्पसानो वैष्णवी लोकैहमादयन्तां स्वाहा कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा भू स्वाहा अग्ने इदन्नमः भुव स्वाहा वायव इदन्नमः सुव स्वाहा सूर्याय इदन्नमः रङ्गमण्डपस्तावाहिताभ्यः सर्वाभ्यो देवताभ्यो हवनाख्यं कर्म करिष्ये वो मा कृष्णे नृजधा वर्तमानो निवेशनं च इदन्नेन सवितारतेन देवो भुवनानि पश्यन् स्वाहा अग्निं दूतं वृणीमहे होतारं विश्ववेशम् अस्य यज्ञस्य स्वाहा तद्रुद्राय प्रचेदसेमि रुष्टमाय दधसे ओदेवसिन्दमुदे स्वाहा आप्याय स्वसमेते विश्वतः सोमवृष्ण्यं भवावादिस्य संगते स्वाहा अप्सुभे सोमो अब्रवेदं दर्विश्वानि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजी स्वाहा गौरी विमायसलिराण्डक्षक्ते कवदे जपदिशा चतुष्पदे अष्टापदे नवपदे बभूवसे सहस्राक्षरपरमेव्योमन् स्वाहा ओम अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागं रेदागं संयमयत् स्वाहा शोनापतिर्भवारक्षराणि वेशने इच्छानशर्मसप्रधा स्वाहा क्षेत्रस्य पतिना वैकुण्ठेन भजयामसे कामश्वं बोधयित्वा तनोगुणादीदृशे स्वाहा ओम उद्बुद्ध्य स्वाग्ने प्रजयाग्रहेण नष्टाभूते सकुन्तले कामयञ्चः पुनः कृण्वग् स्वाहा पितरमिवामनमदाताकं सेवेन्द्रमेदग् स्वाहा इदं विश्वक्रमेन्द्रयधार्थे बुधमडं अमूढमस्य पाकं श्रेय स्वाहा भाद्रदेरुषा पुरुषतः द्राक्षतः सभोभूमि विश्वतो वृत्तादिष्टदशाङ्गलग् स्वाहा बृहस्पते अद्य दर्यो अर्ह आद्यमद्विभाति क्रतुमज्जनेषु यद्धिदयच्चवदर्दभ्यादस्माद्द्रविणं देहि चित्रग् स्वाहा ब्रह्मजज्ञानं प्रथमं पुरस्तात् दिशेपदस्तुरुचो वेन आवह स बुद्धिर्या उपमा अस्य विष्टास्तस्य योनि महदश्च विभस्वाहा इन्द्रं वो विश्वतत्परिहवामहे जनेभ्यः अस्माकमस्तु केवल स्वाहा शुक्रं ते अन्यजेतन्ते अन्यद्विषरूपे अहनीज्यौरिवासे विश्वाहि मायामधिस्वरावो भद्राते इन्द्राणी मातुनारितुपत्नी महमश्रवं नह्यस्यामपरञ्जनसामरते पति स्वाहा इन्द्रवो विश्वतस्वरवामहे इन्द्रमरुत्पहे पाहि सोमञ्जिधाशार्याते अभिपस्सुतस्य तव प्रणीति तव शूरशर्मन्नाभिभासन्ति कवयस्तु यज्ञा स्वाहा ओम शमग्निरग्निभिस्करच्छिन्नस्तपतु सूर्यः शम्भातो भात्परपा अपश्च स्वाहा यमाय सोमगुं सुरदयमाय दुहुता हवेः यमगुं यज्ञो गच्छत्यग्निदूतो अरङ्कृत स्वाहा प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यद्गामास्ते जुहुमस्तन्नो अस्तवयगुस्यामपतयोरयीनां स्वाहा कया नश्चित्र आभुवदोति सदा वृहस्तका कया दृष्टया स्वाहा
आयंगौ पुनः पितरं च प्रयन्तवन्ति नमो सर्पेभ्यो एके च पृथिवी मनो ये अन्तरिक्षे देवितेभ्यो सर्पेभ्यो नमः स्वाहा केतुं कृण्वन्न केतवे पेशो मर्या पेशसे समुद्रजाय स्वाहा चित्र चित्रं चितयं तवस्मे चित्रक्षेत्र चित्रतमं वयोधां चन्द्रं रयं पुरवीरं बृहन्तं चन्द्राभिर्गुणते जीवत्वस्वाहा ब्रह्मा देवानां देवीकवीनां जन्मप्राणां महिषो मृगाणां सेनो गृध्राणां सोमः पवित्रवत्ये तिरेभन् स्वाहा भू स्वाहा अग्ने तन्नमः भव स्वाहा वायवे तन्नमः स्वाहा सूर्याय इदं नमः आवाहित देवता बलि समर्पणानन्तरं पुनः हवनाख्यं कर्म करिष्ये ओम तदंगा नवपदमण्डले महामण्डले च तत्तद्देवताभ्यः क्षीरशर्कराकलादिभिः मध्वाज्यमिति पञ्चमध्वयुक्त पिण्डानि बलिं दद्यात् ओम ओम बहुदेवताभ्यः नमः ओम शेषाय नमः इमं बलिं ददामि कपिलाय नमः इमं बलिं ददामि नागाय नमः एकमेकं नागाय नमः ओम शंखपालाय नमः इमं बलिं ददामि ओम भूधराय नमः इमं बलिं ददामि ओम भूतधराय नमः इमं बलिं ददामि ओम वासुकये नमः इमं बलिं ददामि ओम अनंताय नमः इमं बलिं ददामि ओम वासुकये नमः इमं बलिं ददामि शेषाय नमः इमं बलिं ददामि तक्षकाय नमः इमं बलिं ददामि फणिन्यै नमः इमं बलिं ददामि तक्षकाय नमः इमं बलिं ददामि भीषण्यै नमः इमं बलिं ददामि ओम भ्रामर्यै नमः इमं बलिं ददामि वज्रसेनायै नमः इमं बलिं ददामि कालरात्र्यै नमः इमं बलिं ददामि यमजिह्वायै नमः इमं बलिं ददामि कुमुद्वत्यै नमः इमं बलिं ददामि ओम विद्युज्जिह्वायै नमः इमं बलिं समर्पयामि ओम पुत्रादीनायै नमः इमं बलिं ददामि ओम काल्यै नमः इमं बलिं ददामि ओम दूत्यै नमः इमं बलिं ददामि ओम यमदूत्यै नमः इमं बलिं ददामि सर्पेभ्यो नमः इमं बलिं ददामि आशीविषेभ्यो नमः इमं बलिं ददामि ओम दन्तशूकेभ्यो नमः इमं बलिं ददामि ओम जवराय नमः इमं बलिं ददामि धृतराष्ट्राय नमः इमं बलिं ददामि ऐरावतये नमः इमं बलिं ददामि ऐरावतये नमः इमं बलिं ददामि दन्तुराय नमः इमं बलिं ददामि ओम तापसाय नमः इमं बलिं ददामि तापसाय नमः इमं बलिं ददामि वृद्धश्रवसे नमः इमं बलिं ददामि ओम दूरश्रवसे नमः इमं बलिं ददामि ओम अजगराय नमः इमं बलिं ददामि ओम श्रुतिहुष्टाय नमः इमं बलिं ददामि वेषनाय नमः इमं बलिं ददामि उपरिकाय नमः इमं बलिं ददामि तार्काय नमः इमं बलिं ददामि ओम शिखायै नमः इमं बलिं ददामि अधिशिखायै नमः इमं बलिं ददामि अरुणांगाय नमः इमं बलिं ददामि ओम चक्राय नमः इमं बलिं ददामि विषंगाय नमः इमं बलिं ददामि ओम अजिराय नमः इमं बलिं ददामि ओम महाहवये नमः इमं बलिं ददामि ओम परशुकाय नमः इमं बलिं ददामि सांडाय नमः इमं बलिं ददामि कौस्तुर्याय नमः इमं बलिं ददामि मीजमाय नमः इमं बलिं ददामि पद्माय नमः इमं बलिं ददामि ओम पद्मान्द्रे नमः महापद्माय नमः इमं बलिं ददामि ओम मंडूकाय नमः ओम गुलिकाय नमः इमं बलिं ददामि ओम कंबलाय नमः इमं बलिं ददामि ओम धूमकेतवे नमः इमं बलिं ददामि ओम रेणुकाय नमः इमं बलिं ददामि ओम वागिभ्यो नमः इमं बलिं ददामि वागिभ्यो नमः इमं बलिं ददामि रेणुकाय नमः वासुकये नमः इमं बलिं ददामि ओम वसवे नमः इमं बलिं ददामि कंबलाय नमः इमं बलिं ददामि वासुकये नमः इमं बलिं ददामि नागकन्याभ्यो नमः इमं बलिं ददामि नागपुत्रेभ्यो नमः इमं बलिं ददामि
नागपुत्रेभ्यो नमः इमं बलिं ददामि इंद्राय नमः इमं बलिं ददामि अग्नये नमः इमं बलिं ददामि ओम यमाय नमः इमं बलिं ददामि निरुतये नमः इमं बलिं ददामि वरुणाय नमः इमं बलिं ददामि वरुणाय नमः इमं बलिं ददामि ओम वायवे नमः इमं बलिं ददामि ईशानाय नमः इमं बलिं ददामि ओम इदगं सर्पेभ्यो हविरस्तजुष्टम् आश्लेषायेषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेरः सर्पासो हवमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषानुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि ओम नमोस्तु सर्पेभ्यो ये के च पृथिवीमनु ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्तुषतः कृतं तेभ्यः सर्पेभ्यो नमः या इषवो या दुधानानां ये वा वनस्पति गुम्रणो ये वा वटेतु सेरते तेभ्यः सर्पेभ्यो नमः नमो सर्पेभ्यो ये के च पृथिवीमनु ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः इदगं सर्पेभ्यो हविरस्तुजुष्टम् आश्लेषायेषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषानुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि नागवंशादिदेवताभ्यो नमः इति समस्त बलिहरणानि दद्यात् तदङ्गा आवाह्य देवतावनानन्तरं ज्ञाताज्ञातादिप्रायश्चित्तार्थमनाज्ञातत्रयपूर्वक महापूर्णाहुतिं होष्ये पूर्णाहुतिव्याधिष्ठानदेवताभ्यो नमः स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव अभिमुखो भव स्थिरासनं कुरु स्थिरासनं कुरु पूर्णादिव्याधिष्ठानदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धा आचमनीयं समर्पयामि स्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि वस्त्रार्धेक्षितोपवीतार्धेक्षितान् श्रीगन्धादि हरिद्रादि कुङ्कुमविलेपनं समर्पयामि तदङ्ग द्वादश गृहीते राज्येन तुजं पूरयित्वा एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्टौ नव दश एकादश द्वादश त्याज्यं गृहीत्वा पूर्णाहुति महाजनैः स्पर्शयित्वा आजनेते पराजने दूर्वा आरोहन्ति पुष्पिनीः हृदाश्च पुण्डरीकाणि समुद्रस्य गृहायिमे तदङ्गा सप्तते अग्ने समिधः सप्त जिह्वाः सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वाय सप्तजोरीरापणस्व घृतेन स्वाहा अग्नये सप्तहोत्राय इदं न मम पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति वसोद्धारां जुहोति वसोर्मेधारा तदिति वा एषा हूयते कृतस्य वा एनमेषा धारामस्मिन् लोके पिन्वमानोपतिष्ठत आज्येन जुहोति तेजो वा आज्यं तेजो वसोर्धारा तेजसेवास्मै तेजो वरुन्धेथो कामा वै वसोर्धारा कामानेवावरुन्धे हरि नमः पार्वतीपतये हर हर महादेव हर यज्ञेश्वर भगवान की जय। प्रभ शुक्राय भानवे भरद्वगुं हव्यं मतिं चाग्नये सुपूतं यो देव्यानि मानुषा जनोगुष्यन्तर्विश्वानि विद्मना जिगाते अच्छा गिरो मतयो देवयन्ति रज्ञेयन्ति द्रविणं भिक्षमानाः
सुसंदुषगुं सुप्रतीकग्गुस्पञ्चगुं हव्यवाहमरतिं मानुषाणाम् अग्ने त्वमस्मद्युयोद्यमी वा अग्न अभ्यमन्तकृष्टेः पुनरस्मभ्यगुं सुभिताय देवक्षां विश्वेभिः रजरेभिर्जित्रा नमस्ते गार्हपत्याय नमस्ते दक्षिणाग्नये नम आहवनीयाय महावेद्यै नमो नमः काण्डद्वयोपपाध्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युत गोविन्द माधवानन्दकेशव कृष्ण विष्णो ऋषिकेश वासुदेव नमोऽस्तु ते अहं परस्तादहमवस्तादहं ज्योतिषावितमोपपार इदन्तरिक्षं तदु मे पिता भूदहगुं सूर्यमुभयतो ददर्शाहं भूयासमुत्तवस्तवानानां मत्कर्म कुर्वतां पुंसां कर्मलोपो भवेद्यने तत्कर्मतफलं कुर्यस्तिस्रः कोट्यो महर्षयः अपराधसहस्राणि क्रियन्ते अर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व यज्ञेश्वरा स्वस्ति श्रद्धां मेधां च प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेज आरोग्यं देहि मे हव्यवाहन श्रियं देहि मे हव्यवाहन ॐ नमः इति यस्य स्मृत्यादिनामोक्त्या तपो होमक्रियादिषु यूनं सम्पूर्णतां या सद्यो वन्दे तमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशन यद्धुतं तु मया देव परिपूर्णं तदस्तु ते अनेन सर्पशान्तिमकाख्ये कर्मणि भगवान् सर्वात्मक सर्वं श्रीयज्ञेश्वर सुप्रीणातु यत्फलं यज्ञेश्वरार्पणमस्तु शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति रोचनो रोचमानः शोभनः शोभमानः कल्याणः यज्ञेन यज्ञमयजं तदेवाः तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमान तजन्ते द्रपूर्वे साध्यात् सन्ति देवाः मण्डपस्थावाहिताभ्य सर्वाभ्यो देवताभ्यो नमः यज्ञेश्वराय नमः यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च सम्राजं च विराजं च भिक्षैर्याजनो गृहे लक्ष्मीराक्षस्या मुखे दयामासकुं दजामते हिरण्यपात्रं मधो पूर्णं दधाति मधव्यो सानीति एकधा ब्रह्मणोपहरति एकधे यजमान आयुस्तेजो दधाति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेश्वरं राज्यं महाराज्यमाधिपत्यमयं नागराजवंशदेवताभ्यो नमः कर्पूर आनन्दमङ्गलदिव्य नीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि ब्रह्मण्येश्वर भगवान की जय भगवान की जय राजाधिराजाय प्रतह्यताहिने नमो भजं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यं ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःश्रतिभूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदा आपो ज्योतिरथोऽमृतं ब्रह्म भूर्भुवस्सुवरो यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर रक्ष रक्ष जनार्दन अस्य मण्डपे दिव्य सुवर्णमन्त्रपुष्पाञ्जलितहित भावया आत्मदक्षिणमस्काराञ्जलिं समर्पयामि छत्रमाच्छादयामि चामराभ्यां विजयामि नृत्यं दर्शयामि गीतं श्रावयामि वाद्यं घोषयामि आन्दोलिकानारोहयामि अश्वानारोहयामि सिंहानारोहयामि गजानारोहयामि समस्त राजोपचार देवोपचार भक्तिपचार शक्तिपचार मंत्रोपचार तंत्रोपचार पूजां समर्पयामि अनेन पूर्वसंकल्प प्रकारेण प्रकटितः श्री आश्लेषाबलि सर्पशान्तिमकाख्यैः कर्मणि करिष्यमाणः एतत्फलं परमेश्वर सुप्रिय सुप्रसन्ना वरदा भवतु एतत्फलं परमेश्वरार्पणमस्तु यज्ञेन यज्ञमयजं तदेवाः तानि धर्माणि प्रथमान्यासन्न देहनागं महिमान तजन्ते यत्र पूर्वे साध्यात् सन्ति देवाः मण्डपस्थावाहिताभ्यः सर्वाभ्यो देवताभ्यो नमः यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च
नमो सर्पेभ्यो ये केज पृथिवी मनु ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः यो वैतां ब्रह्मणो वेदा अमृतेनावृतां पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां ददुः भागधेयैनैवैनं प्रणयति ब्राह्मण आरुषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदवित् ब्राह्मणे वसन्ति तस्माद् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यात् आश्लीलङ्कीर्तये देता एव देवताः प्रीणाति पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्रमुत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेन आप्नोति सर्वं जयति शतमानं भवति शतायुः पुरुषः शतेन्द्रिय ఆయుష్యేవేంద్రియే ప్రతిష్టతి. భక్త మహాశయులందరూ కూడా ఇవాళ ఆశ్లేష నక్షత్ర సందర్భంగా మనము చేసుకున్నటువంటి ఈ సర్పబలి సర్పశాంతి ఈ గోదావరి నదీ తీరాన ముక్తేశ్వర స్వామి దేవతా సన్నిధిలో జరిగినటువంటి ఈ కార్యక్రమము హోమంతో పూర్ణాహుతితో మనం పూర్తి చేసుకున్నాము. కాబట్టి ఇవాళ పొద్దునుండి అభిషేకము అర్చనాదులు హోమము ఈ బలిహరణ మొత్తం ప్రకారం పూర్తయిన తర్వాత మీకు ఇస్తున్నటువంటి ప్రసాదము ఈ ఏవైతే ఈ నాగప్రతిమలు ఉన్నాయో అవన్నీ కూడా మీకు ఇంటి వద్దకు పంపించడం జరుగుతుంది. అది మీరు ఓపెన్ చేయకుండా మీ దగ్గర ఉన్న దేవాలయాల్లో తీసుకుని వెళ్ళి లేదా మీ దగ్గరలో చెరువు కానీ నదులు కానీ ఉంటే కేవలము చెరువులు నదులు మాత్రమే ఉంటే వేయండి, లేకపోతే దేవాలయంలో హుండీలో కూడా వేయచ్చు. వేసి అక్కడ ఉన్నటువంటి స్థానాచార్యులు ఎవరైతే పురోహితులు అక్కడ దేవాలయంలో ఉన్నారో వారికి యథోచితం తోచినంతగా వారికి దక్షిణ ఇచ్చి ఆ యొక్క సుబ్రహ్మణ్యేశ్వరుడు యొక్క కృపకు అందరూ పాత్రులు కాగరని మనవి. సర్వే జనాః సుఖినో భవంతు.